साहब धूपम च दीपम नैवेद्य रखिएगा। धोना होगा ना। धूप जलवा में, दीप जलवा में माचिस है, माचिस कहाँ है? जलवा दवा जलाओ आप। हाँ? दीपक जला हुआ, धूप जला। खाली दीपक जलाओ, बढ़िया से नहीं पकड़ा माचिस से दीपक जलाओ। ये दीपक सीधा ये कैला। ये अगर रख के बाहर सीधा जला करेगा। के जला ले बैठ और सीधा करिए। भागवत जी भगवान की लगे रखना। भगवान ये चले। नैवेद्यं पुरतः संस्थाप धूपं च दीपम। लाइए धूप दीजिए। ले जल्दी का कर। थोड़ा सा जवन चावल टूटा न होए ना, अक्षत पर ओका मंगाइल है। मंगाइले बड़का चावल। 1 किलो आवत है, लंबा लंबा, मतलब पुलाव वाला नहीं, ओका वाला। ओम धूरसि धूर्वधूर्वन्तं धूर्वतं ज्योष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसि वहिनितमगुं जनितमं पपितमं जिष्टतमं देवहूतमं श्रीपुराण पुरुषोत्तमाय नमः। वरुणाय नमः। गङ्गादेव्यै नमः। प्रत्यक्ष दीपमों चंद्रमा मनसो जाक्षोः सूर्यो अजायत सूत्राद् वायुष प्राणस्य मुखादग्निरजायत। प्रत्यक्ष दीपं दर्शयामि। त्रिडात्कै श्री गंगादेव्यै नमः। श्री पुराण पुरुषोत्तमाय नमः। श्री कृष्ण परमात्मने नमः। हस्तो प्रक्षाल्य नैवेद्यम ओम नाभ्या आसीदन्तरिक्षगुं शीर्षो देवो जमवर्ततापद्भ्यां भोमृतिसः श्रोत्रान् तथा लोकान् अकल्पयन्ना नैवेद्यं निवेदयामि। नैवेद्यं ध्यानं ध्यानान्ते आचमनीयं प्रत्यात्मनीयं शुद्धात्मनीयं जलं समर्पयामि। ऋतुफलं ज्याः फलनेर्ज्या फला पुष्पाज्यास्य पुष्पणेः बृहस्पति प्रसोस्तांस्तानो मुञ्चन्नुगोचरफलान् समर्पयामि। ताम्बूलपुङ्गी फलं जत्पुरुषेण अभिघादेवाजिन्यमतं वसन्तोषासीदाज्यं ग्रीकमाजमः शरद्धवे मुखभाषार्थे ताम्बूलपुङ्गी फलं समर्पयामि। प्रसन्नार्थे द्रव्य दक्षिणा हिरण्यगर्भः समृद्धाग्रे भूतस्य जातः पत्रिकासीत् सदाधारपदवीं द्यामुदेमां तस्मै देवाय अभिगाभिधेम। कृताया पूजाया साधुण्यार्थे प्रसन्नार्थे तब दक्षिणां समर्पयामि। एक जगह वरुण देवता का आगे चलो। हाँ, कलश प्रदक्षिणा करेंगे इसे दोनों हाथ से। ओम जय दर्धानि विचरन् त्रिशिखास्तानि गङ्गिणः ते घागं सहस्रयोजने धन्वानि मन्त्रपुष्पाञ्जलि ओम जज्ञेन जिन्नमय जन्त देवास्तानि धर्माणि पदवानि आसन्नाति अनाकं महिमानः सचञ्चत पूर्वेश सन्ति देवाः। सशङ्खचक्रं सकरीतकुण्डलं सपीतवस्त्रं सरसीरुहेक्षरं सहारभक्षस्थलकौस्तुभश्रियं नमामि विष्णुं सरसेतुदं। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशहस्ताय जटाचनाय जलाधिनाथाय नमो नमस्ते जलाधिनाथाय नमो नमस्ते। देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणि तरल तरंगे भीष्म जननी मुनिवर कन्ये पतितोद्धारिणि जानी गंगे। श्री गंगादेव्यै नमः। श्री श्याम सदाशिव वासुदेवाय नमः। श्री पुराण पुरुषोत्तमाय नमः। बम्बरुडाय नमः। त्रिविडियै नमः। नमस्कारार्थे मंत्र पुष्पांजलि समर्पयामि। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। बोल गंगा मैया की, गणेश मंगल भगवान की, श्रीमद् भागवत महापुराण की, श्रीमद् भागवत महापुराण की, उमापति महादेव बोलो सत्य सनातन धर्म की जय, पांचों पांडवन की जय, धर्म की, धर्म का प्राणियों में विश्व का गौ माता की, पूज्य व्यास जी महाराज की, सत्य सनातन धर्म की, श्री गंगे मैया की। ओ पार्वती पतये महादेव। जल भरवाएंगे भैया सबसे, खड़े हो जाएंगे दो तीन लोग खड़े हो जाएंगे और कलश।